देशबंधु चित्तरंजन दासः सप्तदिरधिकं अष्टादशशततमे वर्षे नवंबर मासे पञ्चदिनांके कोलकत्तानगरे जातः अयं भारतस्य प्रसिद्धः राजनीतिज्ञः अभिभाषकः कविः स्वतंत्रता संग्राम सेनानी पत्रकारः च आसीत्। तस्य पिता भुवन मोहनदासः कोलकाता उच्च न्यायालयस्य प्रसिद्धः अभिभाषकः आसीत्। भारतदेशे प्रारंभिकीं शिक्षां प्राप्य सः आंग्लदेशे अभिभाषकस्य शिक्षां प्राप्तुं गतवान्। ततः आगत्य सः स्वदेशे अभिभाषकस्य कार्यं कृतवान्। आरंभे सः असफलः जातः, किन्तु अरविन्दघोषं निर्दोषं कारयित्वा सः भारतस्य सर्वश्रेष्ठ अभिभाषकः अभवत्। अनन्तरं सः क्रांतिकारिणां कृते बहुवारं न्यायालये प्रकरणेषु कार्यं कृतवान् तथा च विजयं प्राप्तवान्। षडधिकं एकोनविंशतिशततमे वर्षे सः कांग्रेस दलं प्रविष्टवान्। सप्तदशाधिकं एकोनविंशतिशततमे वर्षे एनी बसंट वर्यां कोलकाता कांग्रेस अध्यक्षां कर्तुं तस्य महत् योगदानम् आसीत्। सः महात्मा गांधेः सत्याग्रहस्य कृते समर्थनं दत्तवान्, किन्तु तस्य असहयोग आंदोलनस्य विरोधं कृतवान्। कांग्रेसस्य निर्णयानुसारं सः अभिभाषकस्य कार्यं त्यक्तवान् तथा च स्वसंपूर्णसंपत्तिं चिकित्साविद्यालयस्य कृते तथा च स्त्रीचिकित्सालयस्य कृते दानं कृतवान्। एतस्मात् कारणादेव जनाः तं देशबन्धुः इति सम्बोधयन्ति। सः राजनीत्यां प्रविश्य स्वतंत्रतायाः कृते बहून् संघर्षान् कृतवान्। एतदर्थं सः सपत्नीकः कारावासमपि गतवान्। सः उत्तमः कविः अपि आसीत्। सागरसंगीत अंतर्यामी किशोर किशोरी इत्यादयः तस्य काव्यग्रन्थाः आसन्। सः इंडिया फॉर इंडियन नामकस्य प्रसिद्धस्य ग्रंथस्य रचनामपि अकरोत्। यदा तस्य राजनीतिकजीवनं चरमोत्कर्षे आसीत् तदा कार्यस्य अधिकता कारणात् तस्य स्वास्थ्यं असमीचीनं जातम्। पञ्चविंशतिरधिकम् एकोनविंशतिशततमे वर्षे सः स्वास्थ्यलाभाय दार्जिलिङ्गं प्रति गतवान्, तथापि तस्य स्वास्थ्यं सम्यक् न अभवत्। महात्मा गांधी अपि तेन सह मेलितुं दार्जिलिङ्गं प्रति गतवान्। पञ्चविंशतिरधिकम् एकोनविंशतिशततमे वर्षे जून मासे षोडशदिनाङ्के सः दिवंगतः जातः। स्वनिधनात् पूर्वमेव सः स्वसंपूर्णां संपत्तिं समाजाय दत्तवान्। यत्र सः निवसति स्म तत्र अधुना चित्तरंजनदास राष्ट्रीय कैंसर संस्थानम् अस्ति। तस्य दार्जिलिंग निवासे अधुना मातृ एवं शिशु संरक्षण केन्द्रम् अस्ति। इतोऽपि तस्य नामना देशे बहूनि संस्थानानि भवनानि मार्गाः च सन्ति।